जावा मध्ये अरे ऑपरेशन विषयस्य स्पोकन ट्युटोरियल अर्थं स्वागतम् अस्मिन् ट्युटोरियल मध्ये वयम् अरे अस्य क्लास कथं इम्पोर्ट् करणीयमिति तथा अरे अस्य क्रियाविषयान् च जानीयाम वयमत्र उबुन्तु वर्जन 1110 ओस् जावा डेवलपमेंट किट 16 एक्लिप्स 370 च उपयुञ्ज्महे पाठमिममनुसर्तुं युष्माकम् अरे अस्य विषये ज्ञानमवश्यकम् न चेत् अधोनिर्दिष्टं जालपुटं पश्यन्तु अर्रे अस्य क्रियाणां मेथड्स् अर्रे इति नाम्नः क्लास् मध्ये उपलभ्यन्ते तानि उपयोक्तुं तत् क्लास् इम्पोर्ट् करणीयम् तदर्थं इम्पोर्ट् javaयुटिल्.अरेस् इति निर्देशः उपयोक्तव्यः मेथड् एकं तस्य क्लास् तः एक्सेस् कर्तुं शक्नुमः डोट् अपि च मेथड् अनयोः नामनि सम्मेल्य मेथड् एक्सेस् कर्तुं शक्नुमः arrays.toString इत्युक्तं चेत् अरेस् क्लास् अस्य टोस्ट्रिंग मेथड् इत्यर्थः अधुना एक्लिप्स् प्रति गमिष्यामः वयं पूर्वे एव अरेसडेमो नाम्नः क्लास् रचितवन्तः अधुना अरेस् इति क्लास् इम्पोर्ट् कुर्मः इम्पोर्ट् स्टेट्मेंट् इतीदं क्लास् अस्य निरूपणात् पूर्वमेव लेखनीयम् तदर्थं पब्लिक क्लास् अस्मात् पूर्वं इम्पोर्ट् javaयुटिल् अरेस् इति टङ्कयित्वा सेमिकोलन् नुदतु निर्देशोऽयं जावा इतीदं युटिल् इति पैकेज युक्तं तथा अरेस् इति क्लास् युक्तं च अस्माभिः अधुना इदं इम्पोर्ट् करणीयम् इति आज्ञापयति अधुना अरे एकं योजयाम मेन् मेथड् मध्ये इन्ट् मार्क्स् स्क्वेर् ब्रेकेट् उद्घाट्य पिधाय समचिह्नं ब्रेकेट् मध्ये 2 7 5 4 8 इति टङ्कयतु वयमधुना अरेस् क्लास् मध्ये विद्यमानं मेथड् उपयुज्य अर्रे इतीदं स्ट्रिंग रूपे निरूप्य प्रिंट् कुर्मः अतः स्ट्रिंग एमएसटीआर समम् arrays.toString इति टङ्कयित्वा ब्रेकेट् मध्ये अर्रे नमे मार्क्स् यदस्ति तत् टङ्कयाम toString इति मेथड् अर्रे इतीदं स्ट्रिंग रूपे निरूपयति मार्क्स् इतीदं मुद्रापयामः तदर्थं सिस्टम् डोट् आउट डोट् प्रिंटल्न ब्रेकेट् मध्ये एमएसटीआर इति टङ्कयतु फलितं द्रष्टुं व्यवस्थां रक्षयित्वा रन् कुर्मः फलिते पश्यामः यत् टोस्ट्रिंग मेथड् अर्रे इतीदं स्ट्रिंग रूपे निरूपयति अधुना अर्रे एलिमेण्ट्स् इतीमानि वृद्धिक्रमे नियोजनं कथमिति पश्यामः तदर्थं arrays.toString पङ्क्तेः पूर्वं arrays.sort इति टङ्कयतु ब्रेकेट् मध्ये अर्रे नमे अर्थात् मार्क्स् इति टङ्कयतु अरेस् क्लास् अस्य सोर्ट् मेथड् यदस्ति तत् तस्मै प्रेषितं अर्रे इतीदं वृद्धिक्रमे योजयति अर्थात् वयमधुना मार्क्स् अर्रे अस्य एलिमेण्ट्स् यानि सन्ति तानि वृद्धिक्रमे नियोज्य तस्य स्ट्रिंग रूपं प्रिंट् कुर्वन्तः स्मः फलितं द्रष्टुं रक्षित्वा रन् करोतु फलिते दृष्टं यत् सोर्ट् मेथड् अनेन अर्रे इतीदं वृद्धिक्रमे योजितम् सोर्ट् मेथड् अर्रे अस्य क्रमाङ्कं परिवर्तयत् क्रममिमं इन्प्लेस सोर्टिंग इति उच्यते अर्थात् सोर्टिंग अस्य परिणामेन अर्रे एलिमेण्ट्स् येषां स्थानं परिवर्तितम् वयमधुना फिल मेथड् विषयं ज्ञास्यामः फिल मेथड् आर्ग्युमेण्ट् द्वयं गृह्णाति सोर्टिंग मेथड् अस्य पङ्क्तिं निष्कासयतु arrays.fill ब्रेकेट् मध्ये अर्रे नमे अर्थात् मार्क्स् इति टङ्कयतु
इदमस्माभिः दत्तं प्रथमम् आर्ग्युमेंट् वर्तते अपि च अस्माभिर्दास्यमानं नूतनमूल्यं द्वितीयम् आर्ग्युमेंट् भविष्यति अतः 6 इति टङ्कयित्वा ब्रेकेट् पिधाय सेमिकोलन् नुदतु रक्षयित्वा रन् करोतु नामानुसारं फिल मेथड अस्माभिः प्रेषितम् आर्ग्युमेंट् 6 इतीदम् अर्रे मध्ये योजयति वयमधुना कॉपी ओफ मेथड विषयं ज्ञास्यामः वयमधुना मार्क्स् अर्रे अस्य सर्वाणि एलिमेंट्स् इतीमानि मार्क्स् कॉपी अर्रे अस्मै कॉपी कुर्मः arrays.fill इदं निष्कासयतु अपि च इन्ट् मार्क्स् कॉपी स्क्वेर ब्रैकेट सेमिकोलन् इति टङ्कयतु अग्रिमपङ्क्तौ मार्क्स् कॉपी समम् arrays.copy of फक्किकाय मार्क्स् 5 सेमिकोलन् इति टङ्कयतु मेथड् इदम् आर्ग्युमेंट् द्वयं प्राप्नोति यस्मात् अर्रे इत्यस्मात् एलिमेंट्स् कॉपी कुर्मः तस्य अर्रे अस्य नाम अर्थात् मार्क्स् यदस्ति तदेव प्रथमम् आर्ग्युमेंट् वर्तते कॉपी क्रियमाणम् एलिमेंट् संख्या अर्थात् 5 यदस्ति तद्द्वितीयम् अग्रे arrays.toString मध्ये मार्क्स् इतीदं मार्क्स् कॉपी इति परिवर्तयतु व्यवस्थां रक्षित्वा रन् करोतु वयं मार्क्स् अर्रे अस्य एलिमेंट्स् मार्क्स् कॉपी अर्रे अस्मै कॉपी अभूवन्निति पश्यन्तः स्मः अधुना एलिमेंट् अस्य संख्यां परिवर्तयन्ति चेत् किं भवति इति पश्यामः अतः 5 इदं 3 इति परिवर्तयतु सञ्चिकां रक्षित्वा रन् करोतु अधुना वयं 3 एलिमेंट्स् कॉपी अभवन्निति पश्यामः अधुना कॉपी क्रियमाणस्य एलिमेंट् अस्य संख्या मेन् अर्रे मध्ये वर्तमानस्य एलिमेंट् इत्येषां संख्यायाः अधिकं चेत् किं भवति इति पश्यामः 3 इदं 8 इति परिवर्तयतु व्यवस्थां रक्षित्वा रन् करोतु अन्यानि एलिमेंट्स् डिफॉल्ट् मूल्याय 0 अस्मै दत्तमिति पश्यामः अग्रे मूल्यानां व्याप्तिं कथं कॉपी करणीयमिति पश्यामः तदर्थं कॉपी ओफ इतीदं कॉपी ओफ रङ्गे इति अपि च 8 इदं 1 4 इति परिवर्तयतु मेथड इदम् अर्रे अस्य इंडेक्स 1 तः 3 पर्यन्तस्य सर्वाणि एलिमेंट्स् कॉपी करोति सेव् कृत्वा रन् करोतु फलिते इंडेक्स 1 तः 3 पर्यन्तानि सर्वाणि एलिमेंट्स् कॉपी अभवन्निति पश्यामः 1 4 इतीदम् आर्ग्युमेंट् कृत्वा दत्तमिति पश्यन्तु तथापि 4 पङ्क्तौ विद्यमानम् एलिमेंट् कॉपी नाभूत् केवलम् इंडेक्स 3 पर्यन्तानि एलिमेंट्स् कॉपी अभूवन् दत्तायाः व्याप्त्याः पूर्वतन इंडेक्स मध्ये एव इयं प्रक्रिया रुध्यते अतः गुणमिदं व्याप्त्याः नैरन्तर्यं नयति इति ज्ञायते फक्किकायां 0,4 इतीदं 0 तः 3 पर्यन्तानि एलिमेंट्स् द्योतयति फक्किकायां 4,6 इतीदं 4 तः 5 पर्यन्तानि एलिमेंट्स् द्योतयति अतः फक्किकायां 0,4 धनचिह्नं फक्किकायां 4,6 समं फक्किकायां 0,5 इति सम्भवति वयं पाठस्यान्तं प्राप्तवन्तः पाठेऽस्मिन् वयम् अरेस् इति क्लास् कथम् इम्पोर्ट् करणीयमिति अपि च toString सोर्ट् कॉपी फिल इत्यादीनाम् अर्रे इत्येतेषां क्रियाः ज्ञातवन्तः स्वाभ्यासार्थम् arrays.equals मेथड विषयं पठित्वा तस्य क्रियाः ज्ञास्यथ
स्पोकन ट्युटोरियल प्रोजेक्ट विषये इतोप्यधिकं ज्ञातुं कृपया अधो विद्यमानं वीडियो पश्यन्तु http://spokentutorial.org/what is a spoken tutorial एतत् स्पोकन ट्युटोरियल प्रोजेक्ट इत्यस्य सारांशं दर्शयति यदि भवतां समीपे उत्तमं बैंडविड्थ नास्ति तर्हि एतत् अवचित्य पश्यतु स्पोकन ट्युटोरियल टीम पाठमिदम् उपयुज्य कार्यशालां चालयति ये ऑनलाइन परीक्षायाम् उत्तीर्णतां यान्ति तेभ्यः प्रमाणपत्रमपि ददाति अधिकविवरणार्थं contact@spoken-tutorial.org इति अणुसङ्केते सम्पृच्यताम् स्पोकन ट्युटोरियल प्रोजेक्ट टॉक टू अ टीचर इति परियोजनायाः भागः अस्ति इमं प्रकल्पं राष्ट्रियसाक्षरता मिशन इति संस्था आईसीटी म्हृद् भारत सर्वकार इत्यस्य माध्यमेन समर्थितवती अस्ति अधिकविवरणार्थं spoken-tutorial.org/nmeict-intro इत्यत्र पश्यन्तु ट्युटोरियल इदं टैलेंट स्प्रिंट द्वारा प्रकाशितमस्ति धन्यवादाः अनुवादकः प्रवाचकश्च विद्वान् नवीन् भट्टः उप्पिनपत्तनम्